श्री सदाशिवकवच स्तोत्रम् श्रीदेव्योवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच विनियोगः प्रसादामन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंशार्णस्वरूपधृक् द्वाविंशार्णात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वास्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तु सोभीष्टं फलमाप्नुयात् पूजा काले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कंठे यो धारयेतेदत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुधीः सम्प्राप्य महतीं लक्ष्मीम् अन्ते मध्येहरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदि छेदात्मनो हितं यो अर्चयेद् गन्धपुष्पाद्यः कवचं मन्मुखोदितं तेनार्चिता महादेवी
सर्वे देवान् संशयः। श्री भैरवतन्त्रे श्री सदाशिव कवचम् श्री शिवार्पणमस्तु। श्रीदेव्योवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच विनियोगः प्रसादामन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंशार्णस्वरूपधृक् द्वाविंशार्णात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वास्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तु सोभीष्टं फलमाप्नुयात् पूजा काले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कंठे यो धारयेतेदत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरोपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं यो अर्चयेद् गन्धपुष्पा
द्यः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवान् संशयः। श्री भैरवतन्त्रे श्री सदाशिवकवचं श्री शिवार्पणमस्तु। श्रीदेव्योवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच विनियोगः प्रसादामन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंशार्णस्वरूपधृक् द्वाविंशार्णात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वास्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तु सोभीष्टं फलमाप्नुयात् पूजा काले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेतेदत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरोपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे
यदि छेदात्मनो हितं यो अर्चयेद् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवान् संशयः। श्री भैरवतन्त्रे श्री सदाशिवकवचं श्री शिवार्पणमस्तु। श्रीदेव्योवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच विनियोगः प्रसादामन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंशार्णस्वरूपधृक् द्वाविंशार्णात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वास्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तु सोभीष्टं फलमाप्नुयात् पूजा काले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेतेदत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरोपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे
तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं यो अर्चयेद् गन्धपुष्पाद्यः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्री भैरवतन्त्रे श्री सदाशिवकवचं श्री शिवार्पणमस्तु। श्रीदेव्योवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच विनियोगः प्रसादामन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंशार्णस्वरूपधृक् द्वाविंशार्णात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वास्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तु सोभीष्टं फलमाप्नुयात् पूजा काले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कंठे यो धारयेतेदत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरोपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत्
अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदि छेदात्मनो हितं यो अर्चयेद् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवान् संशयः। श्री भैरवतन्त्रे श्री सदाशिव कवचं श्री शिवार्पणमस्तु। श्रीदेव्योवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच विनियोगः प्रसादामन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आस्यं रक्षतु मे सदा वटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षट्त्रिंशार्णस्वरूपधृक् द्वाविंशार्णात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीज स्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणास्यं तत्पुरुषः पायान्मे गिरिनायकः अघोराख्यो महादेवः पूर्वास्यं परिरक्षतु वामदेवः पश्चिमास्यं सदा मे परिरक्षतु उत्तरास्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तु सोभीष्टं फलमाप्नुयात् पूजा काले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिश्रीकान्तिमेधायुः सहितो भवति ध्रुवं कण्ठे यो धारयेतेदत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वश्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशी अणिमाद्यष्टसिद्धयः भूर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत् सुधीः सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरोपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन
शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं यो अर्चयेद् गन्धपुष्पाद्यः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्री भैरवतन्त्रे श्री सदाशिव कवचं श्री शिवार्पणमस्तु।